श्रीगुरुभ्यो नमः। वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अथ नवमं व्याकरणाधिकरणम्। अस्मिन् अधिकरणे व्याकरणस्य कथं धर्मे प्रामाण्यं वर्तते, धर्म निरूपणे व्याकरणं कथम् उपकरोति, व्याकरणस्य प्रामाण्यम् अस्ति न वा इति विचारः। वस्तुगत्या अत्र कश्चन प्रश्नः भवेत्। व्याकरणं स्मृतिः भवति चेत् स्मृतेः धर्मे प्रामाण्यं पूर्वमेव निरूपितं वर्तते। स्मृत्यधिकरणे स्मृतेः धर्म प्रामाण्यं, धर्मे प्रमाणं कथं स्मृतिः भवितुमर्हति इति पूर्वमेव निरूपितम्। तर्हि तेनैव स्मृतिभूतस्य व्याकरणस्य प्रामाण्यं सिद्धम्। तर्हि पुनः अत्र किमर्थम् आक्षिप्यते इति प्रश्नः भवेत्। प्रश्नः अवगतः वा? अवगतवान्। तदानीम् उच्यते स्मृतेः अन्यापेक्षया अस्मिन् शास्त्रे व्याकरणस्य अन्य स्मृत्यपेक्षया व्याकरणस्य अस्मिन् शास्त्रे महदुपकारः वर्तते। अतः विशिष्य व्याकरणविषये विचारः क्रियते इति एकम् उत्तरम्। अन्यच्च स्मृत्यधिकरणसिद्धमपि व्याकरणप्रामाण्यं पुनः अत्र आक्षिप्य समाधीयते। स्मृत्यधिकरणेन व्याकरणस्य प्रामाण्यं सिद्धं। कुतः? व्याकरणशास्त्रमपि स्मृतिरूपमेव वर्तते, स्मृतिः एव। यदि स्मृत्यधिकरणेन सर्वासां स्मृतीनां प्रामाण्यं सिद्धम् इति उच्यते तर्हि अस्यापि व्याकरणस्य प्रामाण्यं सिद्धमेव। अथापि आक्षिप्य अत्र समाधीयते। आक्षिप्य समाधीयते इत्यस्य अयम् अभिप्रायः, व्याकरणं प्रमाणं न वा धर्मे इति सन्दिह्य संशयं कृत्वा पुनः समाधानं दीयते। तत्र किं कारणम् इत्युक्ते पूर्वोक्तरीत्या व्याकरणस्मृतेः अत्र उपयोगः महान् अस्ति। अधुना संगतिः का संगतिः उक्ता? आक्षेपिकी संगतिः अस्ति इति ज्ञातव्यम्। अधिकरणे विद्यमान श्लोकं पठामि। गोगाव्यादिषु साधुत्वे प्रयोगे वा न कश्चन नियमोऽत्रास्ति वा नास्ति व्याकृतेर्मूलवर्जनात् साधूनेव प्रयुञ्जीत गवाद्या एव साधवः इत्यस्ति नियमः पूर्वव्याकृतिमूलतः। व्याकरण अभिज्ञैः सास्नादिमद्वस्तुनि गौः इत्येषः शब्दः प्रयुज्यते। पश्यन्तु, व्याकरण अभिज्ञः इत्युक्ते व्याकरण पंडितः, व्याकरणं सम्यक् जानाति तादृशः कश्चन पंडितः गौः इति एनं शब्दं कुत्र उपयुङ्क्ते? सास्नादिमद्वस्तूनि। सास्ना इत्यस्य अर्थः ज्ञायते वा? ज्ञायते न। ककुदि ककुदि कण्ठस्य अधः अधोभागे किञ्चित् चर्म भवति, अवलम्बमानं भवति किञ्चित्।
तदेव सास्ना इति उच्यते। तत् केवलं किं गोः एव भवति। इदमेव लक्षणम् इत्यपि अस्माभिः आसकृत् पठितं स्यात्। तादृशपदार्थे गोशब्दस्य प्रयोगं करोति। कः करोति? पंडितः, व्याकरण अभिज्ञः। वैयाकरणः इति नास्ति, ये वैयाकरणः इत्युक्ते तस्मिन् शास्त्रे निपुणः इति न, अस्माभिरपि तत् एवमेव उपयुज्यते किल। पंडितैः ये शब्द तदर्थ अभिज्ञाः वर्तन्ते ते सर्वेपि एवमेव वदन्ति। सास्नादिमद्वस्तुनि गौः इत्येषः शब्दः प्रयुज्यते। तदनभिज्ञैस्तु ये एतादृश शब्दार्थ संबंध अनभिज्ञाः वर्तन्ते ते स्वस्व देशीय भाषाम् अनुसृत्य तत्र तत्र प्रांतीय भाषासु भिन्नाः शब्दाः भवन्ति। कथं पश्यन्तु, गावी, गोणी, गोपोतलिका इत्येवमादयः शब्दाः प्रयुज्यन्ते। कैः? तदनभिज्ञैः, व्याकरण अनभिज्ञैः गोरूप पदार्थे एतादृश शब्दाः उपयुज्यन्ते, प्रयुज्यन्ते इति स्थितिः। पंक्त्योः अर्थः गृहीतः किल। तत्र ईदृशः एव शब्दः साधुः न ईदृशः इत्यस्मिन्नर्थे नियामकं नास्ति। पश्यन्तु, कश्चन पंडितः किं करोति? गवि गोशब्दं प्रयुङ्क्ते, अन्यः अनभिज्ञः सः किं करोति? गावीति वा गोणीति वा किमपि वदति। तत्र अयमेव शब्दः अस्मिन्नर्थे प्रयोक्तव्यः इति कः नियमः? गोशब्द प्रयोगेनापि सः पदार्थः बुध्यते, एवं गोपोतलिका इति शब्देनापि व्यवहारः क्रियते, सः पदार्थः गृह्यते च। तर्हि तत्र अयमेव शब्दः साधुः अस्मिन्नर्थे गोरूप पदार्थे वक्तव्ये अयमेव गोशब्दः साधुशब्दः, अन्यः शब्दः असाधुः इत्यत्र कः नियमः अस्ति? कोऽपि नियमः नास्ति इति कः वदति? पूर्वपक्षी कथयति। पश्यन्तु, तत्र ईदृशः एव शब्दः साधुः न ईदृशः इत्यस्मिन्नर्थे नियामकं नास्ति। तथा प्रयोगे अपि तन्नास्ति। ईदृशः एव शब्दः प्रयोक्तव्यः न ईदृशः इत्युक्ते पश्यन्तु, अत्र संशयद्वयं प्रदर्श्यते। ईदृशः एव शब्दः साधुः, ईदृशः न साधुः इत्युक्ते पश्यन्तु, अहम् अन्यद् उदाहरणं वदामि। रामः इति वर्तते किल। रामः इति प्रथमा विभक्तौ एकवचनान्त शब्दः रामः। तमेव शब्दमहम् एवं वदामि, रामु इति वदामि। अधुना रामः समीचीनः वा रामुः इति वा? उभयोर्मध्ये कः समीचीनः? रामः इति कथं वक्तुं शक्यते इति अहं पृच्छामि, बलात् पृच्छामि। पूर्वपक्षी रूपेण स्थित्वा अहं पृच्छामि, किमर्थं तथैव वक्तव्यं रामः इति? रामः इति शब्दः यथा साधुः भवति तद्वदेव रामुः इत्यपि साधुः एव। मम ग्रामे तथैव व्यवहारः, सर्वे जानन्ति। रामुः इति वदामि चेत् अयं रामं वक्ति इति सर्वे जानन्ति। तर्हि एवमेव वक्तव्यः इति को नियमः? अधुना पश्यन्तु, इदं मया किमर्थम् उक्तं? शब्दस्वरूपम् एवमेव भवेत् इत्यत्र नियमो नास्ति। अधुना यः नियमः उक्तः नास्ति इति सः शब्दस्वरूपविषयकः नियमः। सम्यक् गृहीतं वा? अग्रे कश्चन संशयः। तत्र पश्यन्तु, गौः वक्तव्या, तास्नादिमति यः पदार्थः सः वक्तव्यः। तदानीं गौः, इयं गौः इति
गो शब्दः समीचीनः वा गावी इति शब्दः समीचीनः वा? तथा वस्तुस्थितिम् अहं पृच्छामि, पूर्वपक्षे कथमस्ति इति न, वस्तुस्थितिं पृच्छामि। गौः गौः इति शब्दः एव समीचीनः किल? आम्। अधुना पूर्वपक्षी पृच्छति तथा कः अस्ति नियमः? गावी इति वदामि, गावी इति शब्दः अपि गोव्यक्तिमेव बोधयति। तत् ये जानन्ति तेषामेव किल बोधः भवति। न मध्ये विच्छेदः जातः। न ये तच्छब्दं येन तच्छब्दं शब्दः ज्ञायते तेषामेव बोधः भवति। एवं तदस्ति तदस्ति, परन्तु अयमेव शब्दः समीचीनः साधुः इति न वक्तुं शक्यते किल? पूर्वपक्षे स्थित्वा अयं प्रश्नः। इदं मया किमर्थम् आरब्धम् इत्युक्ते अत्र संशयद्वयं वर्तते, न एकः संशयः। प्रथमः संशयः कः अस्ति इत्युक्ते शब्दस्वरूपविषये। इत्युक्ते रामः एव वक्तव्यः, रामुः इति न वक्तव्यः इति स्वरूपविषये। रामः इत्येव साधुशब्दः, रामुः इति प्रथमान्त एकवचने असाधुशब्दः इति उच्यते किल? अयं प्रश्नः शब्दस्वरूपविषये प्रश्नः। अग्रिमः यः द्वितीयः प्रश्नः सः स्वरूपविषये नास्ति, अस्मिन् अर्थे अयं शब्दः साधुः अयं शब्दः असाधुः इति प्रयोगविषये। सम्यक् अर्थः गृहीतः वा? अहम् एकवारं तमिळ् भाषायां वदामि. ரெண்டு விதமான கேள்வி, ஒரே கேள்வி இல்லை. எப்படின்னு பாருங்க. முதல் கேள்வி பிரதமா விபக்தியில ராமஹா தான் சொல்லணும் ஏகவச்சனம், ராமுன்னு சொல்லக்கூடாது அப்படின்னு சொல்றோமே. இது எதுக்கு சம்பந்தப்பட்ட கேள்வி அப்படின்னு கேட்டால் சப்த ஸ்வரூபத்துக்கு சம்பந்தப்பட்ட கேள்வி இல்லையா? அப்போ இப்ப நம்ம உதாரணத்துக்கு பாருங்க, பத்தின்னு சப்தா இருக்கா? இதனுடைய பிரதமா விபக்தி என்ன வரும் தெரியுமா? பந்தாஹ, பந்தானோ, பந்தானஹான்னு வரும். இப்போ யாராவது ஒரு குழந்தை அதை தெரியாம வித்தியாசமா ஆரம்பிக்கும் அப்படின்னு தெரியாம வேற ஏதோ ஒன்று ஆரம்பிச்சா வச்சுக்கோ, தப்பு அப்படின்னு நம்ம சொல்றோமா இல்லையா? இப்ப தப்புன்னு சொல்றோமே, இது சப்த ஸ்வரூப விஷயத்துல தப்புன்னு சொல்றோமா, இல்ல இந்த சப்தம் இந்த அர்த்தத்தை கொடுக்காது அப்படின்னு சொல்றோமா? அதாவது பதி அர்த்தத்தை கொடுக்காது, வழிங்கிற அர்த்தத்துல இந்த சப்தம் வராது அப்படிங்கிற அர்த்தத்தை சொல்றோமா? ஸ்வரூப விஷயத்துல, ஸ்வரூப விஷயத்துல சப்தா பந்தாஹன்னு தான் சொல்லணும் பிரதமா பக்தி ஏகவச்சனத்துல, வேற ஏதோ சொல்லக்கூடாது அப்படின்னு அந்த சப்த ஸ்வரூப விஷயத்துல சாது அசாது பிரயோக தத்திர நிரூபியதே இல்லையா? இது ஒரு கேள்வி. ரெண்டாவது கேள்வி பாருங்க, கௌஹுங்கிற அர்த்தத்தை கொடுக்கறதுக்கு, பசுங்கிற அர்த்தத்தை கொடுக்கறதுக்கு கோ சப்தத்தை தான் சொல்லணும், காவிங்கிற சப்தத்தை சொல்லக்கூடாது அப்படின்னு விசாரம் பண்றோம். இப்போ பண்ற விசாரம் சப்த ஸ்வரூப விசாரம் இல்ல, சப்த பிரயோகி விசார. இந்த அர்த்தத்தை கொடுக்கறதுக்கு இந்த சப்தத்தை தான் சொல்லணும், அதுதான் சாது பிரயோக. ரெண்டு சம்சயத்துக்கும் வித்தியாசம் புரிஞ்சுட்டா இப்போ? अतएव ग्रंथकारः सम्यक्, अतएव ग्रंथकारः किं वदति, तादृश भेद प्रदर्शनार्थम् अयं शब्दः साधुः अयं शब्दः असाधुः इति न नियमो नास्ति नु सोल्रार्. अत्र वदन्ति किल, अयमेव वदन्ति. तस्य अभिप्रायः कः? अयं शब्दः साधुः इत्युक्ते शब्दस्वरूपम् इदं स्वरूपं साधुः भवति, इदं न साधु भवति इत्यभिप्रायः. अग्रिम संशय पूर्वपक्षे एव पृच्छति. प्रश्नद्वयं वर्तते, प्रश्नद्वयस्यापि उत्तरम् अग्रे सिद्धान्तिना उच्यते एव. द्वितीयः प्रश्नः तथा नोच्यते. पश्यतु, अस्मिन् प्रयोगे इत्युक्ते एतादृश अर्थबोधने अयं शब्दः
साधुर्वा न वा इति संशयः, प्रयोगविषयसंशयः। भेदः सम्यक् विहितः किल? तदेव अत्र उच्यते, पश्यन्तु। तत्र ईदृशः एव शब्दः साधुः न ईदृशः इत्यस्मिन् अर्थे नियामकं नास्ति इति शब्दस्वरूपविषये पूर्वपक्षिणा उच्यते। अग्रे तथा प्रयोगे अपि तन्नास्ति। तन्नास्ति इत्युक्ते अयमेव साधुः अयम् असाधुः इति नियमो नास्ति इत्यर्थः। तथा प्रयोगे अपि तन्नास्ति। ईदृशः एव शब्दः प्रयोक्तव्यः न ईदृशः इत्युक्ते गोरूप व्यक्ति बोधने गौः इत्यपि वक्तुं शक्यते, गावी इत्यपि वक्तुं शक्यते, अन्यत् गोणी वा किमपि यत्किमपि उक्तं किल तत् सर्वं वक्तुं शक्यते इत्यभिप्रायः पूर्वपक्षिणः। न तावत् तदानीं कश्चन प्रश्नः भवेत्, एवं वक्तुं न शक्यते वृद्धैः पंडितैः गोरूप व्यक्ति बोधने गौः इत्येव शब्द प्रयोगः क्रियते, न तु गौणी गावी इति पंडितैः तथा व्यवहारः न क्रियते किल। तर्हि पंडित व्यवहारः एव तत्र प्रमाणम् इति कः वदेत्? सिद्धान्ति। सम्यक्, सिद्धान्ति एवं कथयेत्। तन्मनसि निधाय पूर्वपक्षी वदति न तावत् वृद्धव्यवहारः अत्र नियामकः। कुतः? तस्य सर्वेषु शब्देषु समानत्वात्। इत्युक्ते गोशब्दः वा भवतु गौणी शब्दः वा भवतु सर्वत्र वृद्धव्यवहारः वर्तते इति मत्वा सः वदति पूर्वपक्षी। तथा नास्ति वस्तुगत्या, एवं वदति पूर्वपक्षी। पश्यन्तु, अस्मिन् ग्रामे कश्चन वृद्धः अस्ति, पंडितः। सः गोरूप व्यक्तिं बोधयितुं गौणी इति व्यवहारं करोति। कुतः? अस्मिन् देशे स एव शब्दः प्रसिद्धः भवतोक्तरीत्या। तदानीं அது அந்த பாஷையில மட்டும்தானே? तत्र गौणी इति संस्कृतभाषायामेव अस्ति इति विचिन्त्य वदति, न तु प्रान्तीयभाषायां। तदानीं किं भवति? वृद्धव्यवहारः समानः। व्याकरण अभिज्ञः कश्चन गौः इति वदति, तस्मिन् देशे विद्यमानः पण्डितः सः किं वदति? वस्तुगत्या व्याकरण पण्डितः वा इति न ज्ञायते, कश्चन वृद्धः इति चिन्तयतु। सः किं वदति? गौणी इति वदति। तर्हि वृद्धव्यवहारः सर्वत्र समानः। अर्थः अवगतः वा? अवगतः। तदेव वदति न तावत् वृद्धव्यवहारः नियामकः, तस्य वृद्धव्यवहारस्य सर्वेषु शब्देषु समानत्वात्। गोणी गोपोतलिका इति सर्वेषु शब्देषु समानत्वात्। तदानीं पुनः सिद्धान्ती कथयेत्। किं कथयेत्? नापि व्याकरणस्मृतिः नियामिका। भोः, वृद्धव्यवहारः सर्वत्र समानः इति भवता उच्यते। अस्तु, अङ्गीकृत्य अहम् अन्यद् वदामि। किमिति? व्याकरणस्मृतिः प्रमाणं भवति किल। व्याकरणे तु गौः इत्येव वक्तव्यम् इति निर्दिष्टं वर्तते, नियमः कृतः। तर्हि कथं भवता गौणी इति प्रयोक्तुं शक्यते इति सिद्धान्ती पृच्छेत्। तत्सर्वं मनसि निधाय उत्तरं यच्छति पूर्वपक्षी। नापि व्याकरणस्मृतिः नियामिका। व्याकरणस्मृतिः अपि नियामिका न भवति। कुतः इति चेत् व्याकरणस्मृतेः मूलमेव किञ्चिन्नास्ति इति वदति। तस्याः अर्थात् व्याकरणस्मृतेः निर्मूलत्वेन अप्रमाणत्वात्। मूलमेव नास्ति चेत् इयं व्याकरणस्मृतिः कथं प्रमाणं भवति इति सः वदति। न हि अभियुक्तप्रयोगः तन्मूलम्। तदानीं सिद्धान्ती पुनः कथयेत्, भो, कथं व्याकरणस्य मूलं प्रमाणं किमपि नास्ति इति उच्यते? अस्याः व्याकरणस्मृतेः मूलं प्रमाणमस्ति। किं तद् मूलं प्रमाणम् इति चेत् अभियुक्तप्रयोगः इत्युक्ते कुशलानां प्रयोगः। ये पंडिताः वर्तन्ते ते एवमेव प्रयोगं कुर्वन्ति,
तदेव तत्र प्रमाणं व्याकरणस्मृतेः मूलभूतं प्रमाणं किम् इति चेत् पंडितानां प्रयोगः एव। अर्थः गृहीतः वा? गृहीतः। इति सिद्धान्तिना कदाचित् उच्येत इति मत्वा पूर्वपक्षी कथयति न हि अभियुक्त प्रयोगः तन्मूलं व्याकरणस्य मूलम्। कुतः? अन्योन्य आश्रयत्व प्रसंगात्। शास्त्रेषु तत्र तत्र अन्योन्याश्रय दोषः इति कश्चन दोषः उच्यते। सः अधुना अत्र प्रतिपाद्यते, सम्यक् ज्ञातव्यमस्ति। कः अस्ति अन्योन्याश्रयः इति चेत् पश्यन्तु, व्याकरणस्मृतेः मूलं किम् इति अधुना सिद्धान्तिना अभिप्रेतं। किं चिन्तितमस्ति सिद्धान्तिना? व्याकरणशास्त्रस्य मूलं किम् इति किम् उक्तं? पंडितानां प्रयोगः इति उक्तं। सम्यक्। तर्हि व्याकरणस्य मूलं भवति पंडितानां प्रयोगः, कुशलानां प्रयोगः भवतु। पश्यन्तु, अयमेव प्रयोगः साधुः इत्यत्र प्रमाणं किम्? अधुनापि किञ्चित् उक्तं, पंडितानाम् अयं पंडितः व्याकरण अभिज्ञः अनेन किञ्चित् उच्यते, अतः इदं प्रमाणम् इत्येव किल लोके व्यवहारः क्रियते। तर्हि पश्यतु, प्रयोगे अयं प्रयोगः साधुः अयं प्रयोगः असाधुः इति कथं भवता उच्यते इति पृच्छामश्चेत् सिद्धान्ती किं कथयति? अयं प्रयोगः पंडितैः कृतः वर्तते, अतः अयं प्रयोगः साधु प्रयोगः इति वदति सिद्धान्ती। भवतु, अस्य प्रयोगस्य मूलं किम्? अयं पंडितः व्याकरण पंडितः अस्ति, व्याकरणं ज्ञातवान् अस्ति, अत एव अयं प्रयोगः साधुः इति वदति। भवतु, व्याकरणस्य प्रमाणं किम् इति चेत् पंडितानां प्रयोगः इति वदति। तर्हि अन्योन्याश्रयः अस्ति किल? तदेव अत्र उच्यते। व्याकरणस्मृतेः कथम् अन्योन्याश्रयत्वम् इति ग्रन्थकारः एव प्रदर्शयति। व्याकरणस्मृतेः प्रामाण्यसिद्धौ तदनुसारेण प्रयोक्तॄणाम् अभियुक्तत्वसिद्धिः व्याकरणशास्त्रं प्रमाणम् इति यदा सिद्ध्यति तदा एव तादृश व्याकरण अभिज्ञस्य यः प्रयोगः तस्य प्रामाण्य सिद्धिर्भवति। सम्यक् अस्ति वा? भवतु, तर्हि व्याकरणस्य प्रामाण्य सिद्धिः कथम् इति प्रश्नः भवति किल? तदुच्यते तत्सिद्धौ तत्प्रयोगमूलतया इत्युक्ते साधुप्रयोगसिद्ध्यनन्तरं तादृश पंडित प्रयोगं मूलतया व्याकरणस्य प्रामाण्यम् इति अन्योन्याश्रयः। सम्यक् पंक्त्यर्थः गृहीतः वा? पंडित இது மட்டும் புரியல நான் கடைசியா சொல்றேன், மறுபடியும் சொல்றேன். வியாக்கரண ஸ்மிருதிக்கு பிராமாண்யம் சித்திச்சால்தான் அதை வச்சுண்டு அந்த வியாக்கரணம் படிச்ச பண்டிதர்களுடைய பிரயோகத்துக்கு பிராமாண்யம் சித்திக்கும். ஏன்னா இந்த பண்டிதர்களுடைய பிரயோகத்துக்கு பிராமாண்யம் எப்ப சித்திக்கும்னா அந்த வியாக்கரணத்துக்கு முதல்ல பிராமாண்யம் சித்திச்சாதான். மூலபூத பிரயோக மூலபூத வியாக்கரண பிராமாண்ய சித்தியனந்தரமேவ பிரயோகஸ்ய பிராமாண்ய சித்திர்பவதி. ஒரு விஷயம் ஆச்சா? சரி, இந்த பிரயோகத்துக்கு மூலபூதமா எது இருக்குன்னு இப்ப சொல்லிருக்கோம்? வியாக்கரண ஸ்மிருதி. அந்த வியாக்கரண ஸ்மிருதிக்கு எது பிரமாணம்? மூலபூத பிரமாணம் எது? பண்டித பிரயோகம். அப்ப என்ன எடுத்து எதை முதல்ல சித்திக்கணும்? ரெண்டும் சுத்தி சுத்தி வந்துட்டே இருக்கும். அதுதான் சொல்றேன். பாருங்க, இந்த பங்கி அர்த்தம் இப்ப சொன்னதை மனசை வாங்கிட்டு பங்கியை பார்த்தா புரியும். வியாக்கரண ஸ்மிருதேஹே
प्रामाण्य सिद्धौ अर्थात व्याकरण स्मृतेः प्रामाण्य सिद्ध्यनन्तरमेव तदनुसारेण व्याकरणानुसारेण प्रयोक्तॄणां पंडितानां यः प्रयोगः तस्य अभियुक्तत्व सिद्धिः प्रामाण्य सिद्धिः पंडितानाम् अभियुक्तत्वं नाम प्रामाण्य सिद्धिः इति स्थापयतु प्रयोक्तॄणां पंडितानाम् अभियुक्तत्वं नाम सः पंडितः व्याकरण अभिज्ञः इति तदानीमेव सिद्ध्यति प्रयोक्तॄणाम् अभियुक्तत्व सिद्धिः तत्सिद्धौ तत्प्रयोगमूलतया तत्सिद्धौ इत्युक्ते प्रयोक्तॄणाम् अभियुक्तत्वसिद्ध्यनन्तरं तत्प्रयोगमूलतया व्याकरणस्य प्रामाण्यं व्याकरणस्य एतादृशं प्रामाण्यं सिद्ध्यति अभियुक्तत्वमूलतया அப்படின்னு அர்த்தம் அபியுக்தத்துவம் சித்திச்சாதான் அதை மூலமா கொண்டு வியாக்கரணத்துக்கு பிராமாண்யம் சித்தமாகும் तत् सिद्धौ तत्प्रयोग मूलतया व्याकरणस्य प्रामाण्यं तस्मात् नास्ति साधुत्व प्रयोगयोः नियमः अनेन किं सिद्ध्यति अन्ततो गत्वा इत्युक्ते अस्यैव प्रयोगस्य साधुत्वं न अन्यस्य इति नियमो नास्ति सर्वस्यापि प्रयोगस्य प्रामाण्यं वर्तते एव इति पूर्वपक्षः एवं प्राप्ते ब्रूमः साधूनेव प्रयुञ्जीत न तु अपभ्रंशान् इत्यस्ति नियमः आदौ कश्चन नियमः प्रदर्श्यते कः नियमः साधु शब्द प्रयोगः एव कर्तव्यः न असाधु शब्दस्य प्रयोगः इति कश्चन नियमः अस्ति उभयत्र क्रमेण दोष गुणवादिनोः वेदवाक्ययोः श्रवणात् उभयत्र इत्युक्ते साधु प्रयोगे वा असाधु प्रयोगे वा दोष गुणवादिनोः अर्थात साधु प्रयोगे कृते गुणः भवति असाधु प्रयोगे कृते दोषः भवति इति बोधकयोः वेदवाक्ययोः सत्वात् अयं कश्चन नियमः आदृतः कः नियमः साधूनेव प्रयुञ्जीत न असाधून् शब्दान् इति कश्चन नियमः वर्तते अस्य नियमस्य मूलं किमस्ति वेदः सम्यक् अर्थः गृहीतः किल एतावता किम् अवगतं साधु शब्द प्रयोगः एव कर्तव्यः इति ज्ञायते तत्र प्रमाणं प्रदर्शयति अनेन किमुक्तम् आदौ वेदवाक्यमेव तत्र मूलं प्रमाणं वर्तते इति उक्तं तद् अग्रे वक्ष्यति आदौ भाष्य प्रमाणं प्रदर्शयति महाभाष्यम् इति वर्तते तत्र इदं वाक्यमस्ति किमिति एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुक् भवति इति गुणवाक्यम् गुणवाक्यम् इत्युक्ते साधु शब्द प्रयोगे अस्माकं किञ्चित् पुण्यं भवति स एव गुणः इत्युच्यते असाधु प्रयोगे तु पापं भवति तत्र किं प्रमाणं महाभाष्य वाक्यमेव प्रमाणं ते किं वदन्ति एकः कश्चन पुरुषः एकं शब्दं सम्यक् ज्ञात्वा अर्थात् रामः इत्यत्र राम इति प्रातिपदिकं वर्तते विसर्गः सुप्रत्ययस्य विकारः प्रकृति प्रत्यय विवेकपूर्वकं शब्दं जानाति रामः एव साधुः न तु रामुः इति सम्यक् जानाति इति केवलं न सम्यक् प्रयुङ्क्ते समीचीने अर्थे प्रयुङ्क्ते पश्यन्तु बहवः रामाः सन्ति तत्र गत्वा अयं रामः इति वदति पूर्वं मया किमुक्तं रामः एव साधुः रामुः इति असाधुः इत्युक्तं केनचित् पुरुषेण रामुः इत्युक्तं तत् सम्यक् नास्ति कुतः सम्यक् नास्ति तस्य प्रकृतिप्रत्ययज्ञानं समीचीनं नास्ति गुरुः इत्यत्र उः इति भवेत् अन्ते
रामशब्दे तु तथा न भवति, तत्र अह इत्येव अन्ते भवेत्, ज्ञातं किल? अतः तत्र शब्दप्रयुक्तदोषः वर्तते, शब्दस्वरूपप्रयुक्तदोषः। अधुना कश्चन रामः इत्येव वदति, परन्तु कुत्र प्रयुङ्क्ते इत्युक्ते बहुषु रामेषु प्रयुङ्क्ते, बहवः रामाः सन्ति, तान् बोधयितुम् एते रामः इति वदति। अधुना रामः इति शब्दः समीचीनः, परन्तु अस्मिन् अर्थे सः न समीचीनः। इत्युक्ते शब्दस्वरूपं सम्यगेव अस्ति, परन्तु प्रयोगः सम्यक् नास्ति। सः रामुः इति नोक्तवान्, रामः इति उक्तवान्, परन्तु कस्मिन् अर्थे प्रयोक्तव्यम् अस्ति अयं शब्दः, तत्र दोषः तेन कृतः वर्तते। भेदः ज्ञातः वा? ज्ञायते न? तदेव अत्र वदति। तत्र पश्यन्तु, एकः शब्दः सम्यक् ज्ञातः इति वर्तते किल, शब्दस्वरूपज्ञानं सम्यक् यस्य अस्ति इत्यर्थः। अग्रे किमस्ति? सुप्रयुक्तः, सुष्ठु प्रयुक्तः इत्युक्ते समीचीने अर्थे समीचीनं शब्दं प्रयुङ्क्ते। उभयोः भेदः सम्यक् ज्ञायते वा? इत्युक्ते एकः शब्दः सम्यक् ज्ञातः इत्यत्र कः अर्थः, सुप्रयुक्तः इति कः अर्थः? उभयोः भेदः सम्यक् गृहीतः किल? गृहीतः। सम्यक्। सुप्रयुक्तः तदानीं किं भवति? तस्य पुण्यं भवति किल। अतः स्वर्गे लोके कामधुग् भवति। सः शब्दः किं करोति? अस्य वाञ्छितं फलं ददाति। कः? सुष्ठु प्रयुक्तः शब्दः। अत्रापि एकः शब्दः इत्युक्तं, सम्यक् पश्यतु, शब्दः एव किं ददाति? फलं ददाति। एतादृशः सुष्ठु प्रयुक्तः सम्यक् ज्ञातः। सम्यक् ज्ञातः इति तु पुरुषस्य विशेषणं नास्ति, शब्दस्य विशेषणं। सम्यक् ज्ञातः प्रकृतिप्रत्यय पूर्वक शब्दग्रहणं, तादृश गृहीतः शब्दः सः किं करोति? पुण्यं जनयति। स्वर्गे लोके कामधुग् भवति, अपेक्षितफलं यच्छति शब्दः। अर्थः सम्यक् गृहीतः किल भाष्यपङ्क्तेः? गृहीतः। अग्रे पश्यन्तु। सम्यक्। अग्रे तस्मात् ब्राह्मणेन न म्लेच्छितवै। म्लेच्छ इत्युक्ते अपशब्दः इत्यर्थः। अत्र तव्यस्थाने तवै प्रत्ययः वर्तते। न म्लेच्छितव्यम् इत्यर्थः। तवै इत्युक्ते न म्लेच्छितव्यम्, न अपभाषा प्रयोगः कर्तव्यः, अपशब्दः न प्रयोक्तव्यः इत्यर्थः। तस्मात्, तस्मात् इत्युक्ते यस्मात् साधु प्रयोगः एव कर्तव्यः, साधु शब्दः एव वक्तव्यः। तस्मात् ब्राह्मणेन न म्लेच्छितवै नापभाषितवै। म्लेच्छो हवा एष यदपशब्दः, अपशब्दः म्लेच्छः पापजनकः इति दोषवाक्यम्। पश्यन्तु, आरम्भे किम् उक्तम्? उभयत्र क्रमेण दोषगुणवादिनोः वेदवाक्ययोः श्रवणादित्युक्तं किल। इत्युक्ते गुणः साधुशब्दः एव वक्तव्यः, तदानीमेव पुण्यं भवति, अपशब्दप्रयोगे पापं भवति इत्युक्तं किल। तत्र महाभाष्यवाक्येन पुण्यं भवति इति ज्ञायते। सुष्ठु ज्ञातः शब्दः सुप्रयुक्तः चेत् पुण्यं जनयति इति ज्ञायते। अपशब्दभाषणेन पापं भवति इति वेदवाक्येन ज्ञायते। तदेव वाक्यम् अत्र उक्तं, तस्मात् ब्राह्मणेन इति वाक्यं मुण्डकोपनिषदि अस्ति इति ज्ञायते। इति दोषवाक्यम्। यथा प्रयोगे नियमः, अधुना प्रयोगे विषये उक्तं, सुप्रयुक्तः इत्युक्तं किल। प्रयोग विषये इदं प्रमाणं प्रदर्शितं, शब्दस्वरूप विषयेपि इदमेव ज्ञातव्यम्। यथा प्रयोगे नियमः तथा साधुत्वे अपि नियमः द्रष्टव्यः। कथं? गवाद्याः एव साधवः न तु गाव्यादयः। गोरूपव्यक्तिबोधनार्थं गवादयः एव शब्दाः साधवः न तु गाव्यादयः इति। तत् कथं ज्ञायते इत्युक्ते अस्मिन् अर्थे व्याकरणस्य नियामकत्वात्, व्याकरणमेव तत्र प्रमाणम्। न च निर्मूलत्वम्
व्याकरणमेव प्रमाणमिति भवता सिद्धान्तिना उच्यते। व्याकरणस्य किञ्चित् मूलं किमपि नास्ति इति मया पूर्वमेव उक्तं किल इति पृच्छेत् पूर्वपक्षी। तद्वदति न च निर्मूलत्वं व्याकरणस्य मूलं किञ्चित् वर्तते। किं तत्? पूर्वव्याकरणस्य तन्मूलत्वात्। अधुना विद्यमान पाणिनि व्याकरणस्य मूल व्याकरणस्य इत्युक्ते व्याकरणशास्त्रं तु बहुकालादस्ति। अधुना अन्ते अस्माभिः पाणिनिना ये नियमाः उक्ताः ते नियमाः परिपाल्यन्ते। तावता ततः प्राक् व्याकरणशास्त्रमेव नासीत् इति न अर्थः। अधुना विद्यमान व्याकरणस्य मूलभूतम् अन्यत् व्याकरणं भवेत् न भवत्येव। अतएव लोपशाकल्यस्य इत्यादि वदन्ति किल। पाणिनिमहर्षिः अपि शाकल्य मुनेः प्रक्रियायाम् अत्र लोपः भवति, तन्मतानुसारेण लोपः भवति इति वदति। तर्हि तस्य पूर्वमपि व्याकरणशास्त्रम् आसीत् इत्येव किल अर्थः। न एवं सति प्रथम व्याकरणस्य एवं तदस्ति, समीचीनं तदस्ति। तद् कथमिति अग्रे निरूप्यते, तदपि अस्ति। आदौ अधुना विद्यमान व्याकरणस्य मूलभूतं व्याकरणं किञ्चिदस्ति इति आदौ निरूप्यते। ततः परं भवतो उक्त प्रश्नः भवति, तस्यापि उत्तरं दीयते। पश्यन्तु, तत् न च निर्मूलत्वं पूर्वव्याकरणस्य तन्मूलत्वात्। एतदेव अभिप्रेत्य उक्तं तत्र यूपादि करणवत् व्याकरण परंपरायाः अनादित्वात् अनुपलम्भः इति। पश्यन्तु, यूपनिष्ठकरणत्वम् अथवा यूपनिरूपितकरणत्वं वा, यूपनिरूपित इत्युक्ते यूप साधनं यद् भवति, औदुम्बरत्वं वा खादिरत्वं वा इति किमपि भवति किल। तत्र खादिरकाष्ठेन यूपनिर्माणं कर्तव्यम् इति वा, अथवा यूपः एव साधनम् इति वा, तत् कथं वयं जानीमः? एतत् सर्वं यूपः करणं भवति, क्वचित् साधनं भवति, अथवा यूपस्य किञ्चित् साधनं भवति किल। काष्ठः यूपसाधनं भवति किल, तथा वा अस्तु, अथवा यूपनिष्ठं करणत्वं वा भवतु। एतत् सर्वं कथं वयं जानीमः इति चेत् वेदवाक्यवशादेव किल। अन्यथा वयं कथं जानीमः? दध्नि करणत्वम् अस्ति, अग्निहोत्र निरूपितं करणत्वम् अस्ति इति कथं वयं जानीमः? वेदवाक्यादेव किल। इत्युक्ते अनादितः जानीमः यथा, तद्वदेव व्याकरणस्यापि मूलमस्ति इति वदति। पश्यन्तु, तत्र यूपादिकरणवत् व्याकरण परंपरायाः अनादित्वात् अनुपलम्भः। व्याकरण परंपरायाः आदिः कः अस्ति, क्व अस्ति इति वयं नैव जानीमः। कुतः न जानीमः इति चेत् अनादिमत्वादेव। अनादिपरंपरया अत्र व्याकरणशास्त्रं वर्तते, अत एव आदिः न ज्ञायते। किमिव? यूपनिष्ठकरणत्वमिव वा, अथवा यूपनिरूपितकरणत्वमिव वा। तत् कथं वयं जानीमः? कदा यूपे करणत्वं सम्पन्नम् इति प्रष्टुं शक्यते वा? दध्नि कदा करणत्वम् आपन्नम्, अग्निहोत्रनिरूपितं करणत्वं कदा आपन्नम् इति प्रष्टुं शक्यते वा? प्रश्नः गृहीतः वा? गृहीतः न। विषयोऽपि गृहीतः वा? किमिव इति दृष्टान्तः प्रदर्श्यते किल, तत्सर्वं सम्यक् ज्ञातमस्ति वा? ज्ञायते। सम्यक्। तथैव वदति, तत्र यूपादिकरणवत् यूपादिकरणवत् इत्युक्ते यूपं कथं निर्मातव्यम् इति वा, यूपकरणत्वं वा, तत्र कथञ्चित् अस्माभिः स्वीकर्तव्यम् अस्ति। यूपादिकरणवत् व्याकरण परंपरायाः अनादित्वात् अनुपलम्भः इति व्याकरण प्रामाण्यं वेदेनैव साक्षादुपन्यस्तं। पश्यन्तु, व्याकरणं धर्मे प्रमाणं साधु असाधु शब्द निरूपण द्वारा धर्मे प्रमाणं वर्तते। व्याकरणशास्त्रं धर्मे प्रमाणम् अस्ति, धर्म निरूपितं व्याकरणशास्त्रस्य प्रामाण्यं वर्तते। कथं? साधु असाधु शब्द निरूपण प्रयोग निरूपण द्वारा इति केन उक्तं? वेदेनैव साक्षात् उक्तम् इति वदति। व्याकरण प्रामाण्यं वेदेनैव साक्षात् उपन्यस्तं। कुत्र उपन्यस्तं?
सर्वदा उच्यते व्याकरणस्य मूलं वर्तते वेदः वर्तते इति किं तत् प्रदर्शनीयं किल तद्वदति तथा च आथर्वणिकाः आमनन्ति अथर्वणवेदे एतानि वाक्यानि वर्तन्ते किमिति द्वे विद्ये वेदितव्ये इति हस्म यद् ब्रह्मविदो वदन्ति परा चैव अपरा च ब्रह्मविदः वदन्ति परा विद्या अपरा विद्या इति वर्तते इदं द्वयम् अवश्यं ज्ञातव्यं द्वे विद्ये वेदितव्ये तत्र अपरा ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः शिक्षा कल्पः व्याकरणं निरुक्तं छन्दः ज्यौतिषं एतत् सर्वम् अपरा विद्या तत्र व्याकरणमपि अस्ति तर्हि वेदेनैव उक्तं व्याकरणम् अध्येतव्यमिति तर्हि तस्य प्रामाण्यमपि सिद्धमित्येव किल वेदेनैव तद् निरूपितम् अर्थः गृहीतः किल न गृहीतः सम्यक् तदेव उक्तम् इति किञ्च तैत्तिरीयब्राह्मणे अपि व्याकरणस्य उपादेयता नाम कारणत्वम् इत्युक्ते धर्मनिरूपितं धर्मनिरूपकत्वं धर्मं निरूपयति इत्यर्थः बोधयति इत्यर्थः हेतुत्वं धर्मनिरूपणे व्याकरणशास्त्रस्य उपादेयता हेतुता वर्तते कारणत्वम् अस्ति एवं श्रूयते किं श्रूयते वाग्वीपराच्य व्याकृता वदत् ते देवा इन्द्रमब्रुवन् इमां नो वाचं व्याकुर्विति तामिन्द्रो मध्यतो वक्रम्य व्याकरोत् तस्मादियं व्याकृता वागुद्यते इति अस्य अर्थः कः पश्यन्तु इदं वाक्यं कुत्र वर्तते इत्युक्ते ज्योतिष्टोमप्रकरणे वर्तते अत्र अर्थः कः इति पश्यन्तु ज्योतिष्टोमे ऐन्द्रवायवग्रहविधिसन्निधौ पठितः अयम् अर्थवादः तत्स्तुत्यर्थः ज्योतिष्टोम स्तुत्यर्थः अस्य अर्थः सायणाचार्यैः एवं कृतः किमिति या इयं वैदिकमन्त्ररूपा वाक् अस्ति किल सा पूर्वं पराची अर्थात् समुद्रघोषवत् ऐक्यरूपेण दण्डायमाना आसीत् इत्युक्ते पदविच्छेदः वा पश्यन्तु वयं वाक्यं वदामः चेत् रामः ग्रामं गच्छति इति वदामः किल रामः ग्रामं गच्छति इति विभज्य वदामः रामग्रामं गच्छति इति वदामश्चेत् नैव अवगतिः भवेत् श्रोतुः अवगतिर्भवति वा मया अल्पं वाक्यं किञ्चित् प्रयुक्तं बृहद्वाक्यं चेत् नैव अवगतिर्भवति तथा एव आसीत् आदौ पराची आसीत् अर्थात् समुद्रघोषवत् ऐक्यरूपेण दण्डायमाना समुद्रस्य यः घोषः अनुस्यूततया भवेत् तथा आसीत् तस्यां वाचि एतावत् एकं वाक्यम् एवम् अनुस्यूततया आसीत् किल तदानीम् इन्द्रः किं कृतवान् इत्युक्ते एतावद् वाक्यं विभज्य किञ्चित् कार्यं कृतवान् अस्ति किमिति तस्याम् अनुस्यूतमानायां वाचि एतावत् एकं वाक्यं तत्रापि तस्मिन् वाक्ये अपि एतावत् एकं पदं तस्मिन् पदे अपि इयं प्रकृतिः अयं प्रत्ययः इत्येवं विभज्य सर्वतः करणम् அப்படினா इत्युक्ते कः अर्थः एवं विभागं कृत्वा विवेकं कृत्वा प्रकृतिप्रत्यय विवेकं प्रदर्शयति विवेचनं कृत्वा सर्वतः करणं व्याकरणं तद्रहितत्वात् अव्याकृता एव अवदत् प्रवृत्ता पूर्वम् अव्याकृता आसीत् समानरूपतया दण्डायमाना आसीत् वाक् अधुना तु इन्द्रेण किं कृतं वाक्यम् एतावत् पर्यन्तम् अस्ति अत्र कश्चन बोधः जायते इति विभागः इन्द्रेण कृतः अर्थः गृहीतः वा अस्य यजुर्वेदमन्त्रस्य गृहीतः न तद्रहितत्वात् अव्याकृता एव अवदत् प्रवृत्ता पूर्वं तां वाचम् इन्द्रः मध्यतः अवक्रम्य वाक्यपदादिरूपेण तत्र विच्छिद्य विभिन्नां कृतवान् तर्हि
तत्रैव इन्द्रेणापि व्याकरणं दृष्टं वर्तते, व्याकरणं कृतम् इत्युक्ते सम्यक् व्याकृतं तेन इन्द्रेण व्याकृतं वर्तते, तदेव अत्र वदति। इति व्याकर्तारश्च पाणिनि कात्यायन पतञ्जलयः मन्वादि समानाः, तस्मात् साधूनामेव प्रयोगे गवादीनामेव साधुत्वे व्याकरणस्मृतिः प्रमाणम्। पश्यन्तु, गौः रामः इत्यादि शब्दाः एव साधवः, न तु गावी रामुः इत्यादि शब्दाः साधवः इत्यत्रापि व्याकरणं प्रमाणम्। गोरूप व्यक्ति बोधने गौः इत्येव प्रयोक्तव्यः शब्दः, न तु गावी इत्यादि इति प्रयोगे अपि व्याकरणमेव प्रमाणम् इति इदम् अधिकरणम् अत्र समाप्यते। अधुना संग्रहः यः विषयाणां कृतः सः श्लोके वर्तते। पश्यन्तु, गो गाव्यादिषु शब्देषु साधुत्वे तेषां प्रयोगे वा न कञ्चन नियमः अत्र अस्ति इति संशयः पूर्वपक्षस्य। आदौ वा इति उक्तम्, अतः संशयः। गो गाव्यादिषु शब्देषु एतादृशशब्दस्वरूपमेव साधु वर्तते, गाव्यादिस्वरूपं तु असाधु इति वा, अस्मिन्नर्थे अयमेव शब्दः प्रयोक्तव्यः इति प्रयोगे वा न किञ्चित् नियामकम् अस्ति न वा इति संशयः। नास्ति व्याकृतेर्मूलवर्जनात्, व्याकरणं तत्र प्रमाणं भवितुं नार्हति मूलरहितत्वात् इति पूर्वपक्षः। साधूनेव प्रयुञ्जीत इति नियमः कश्चन अस्ति इति सिद्धान्ती आदौ नियमं प्रदर्शयति। अनन्तरं गवाद्या एव साधवः, गवाद्याः एव साधवः, न गौनी इत्यादि शब्दाः, गोनी इत्यादि शब्दाः इत्यस्ति नियमः। तत्र मूलं प्रमाणं किमस्ति इत्युक्ते पूर्वव्याकृतिमूलतः पूर्वव्याकरणमेव तत्र मूलं भवति। तत्र वेदेनैव व्याकरणप्रामाण्यं साधितं वर्तते इति श्लोके विषयसङ्ग्रहः कृतः। अत्रैव गुरुमतमाः अश्वालम्बनशास्त्रस्य दन्त्यतालव्य संशयात् अमात्वे अदन्त्यनिर्णीतिः आप्तोक्तव्याकृतेर्बलात्। अत्र अन्यादृशः पूर्वपक्षः अस्माभिः पूर्वमेव बहुत्र दृष्टः, अप्रामाण्यं कथञ्चित् कथयति पूर्वपक्षी, तद्वदेव अत्रापि अस्ति। अश्वमालभेत इत्यत्र अकार वकारयोः मध्यवर्तिनः वर्णस्य दन्त्यत्वे स्वं धनं। पश्यन्तु, अश्वमालभेत इति वर्तते किल, तत्र अकारोत्तरं यः दन्त्यशकारः वर्तते तत्र श इति वक्तव्यं वा स इति वक्तव्यं वा, तालव्यशकारः वक्तव्यः वा दन्त्यसकारः वक्तव्यः वा इति प्रश्नः। एवं संशयः भवति चेत् कथमिदं प्रमाणं भवितुमर्हति? तदेव वदति, दन्त्यत्वे स्वम् इति भवेत्, अस्वं धनं। तर्हि अश्वमालभेत इति शब्दस्य कः अर्थः? यः निर्धनिकः दरिद्रः वर्तते तम् आलभेत इति अर्थः भवेत्। पश्यन्तु, अश्वमालभेत इत्यत्र अकार वकारयोः मध्यवर्तिनः वर्णस्य दन्त्यत्वे स्वं धनं, स्वम् इति शब्दस्य धनम् इत्यर्थः, तद्रहितं दरिद्रम् आलभेत इत्यर्थः भवति। तालव्यत्वे तु तुरङ्गमवाचित्वं, तुरङ्गमवाचित्वम् इत्युक्ते अश्ववाचित्वम्। अश्व इति शब्दस्य तुरगः तुरङ्गमः सर्वस्यापि शब्दस्य सैव अर्थः कुदिरैनर्थं, तुरङ्गमवाचित्वं भवति। अत्र संशयः, अश्व इति वक्तव्यं वा अश्व इति वक्तव्यं वा? ततः संशयात् अस्य वाक्यस्यैव वेदवाक्यस्यैव अप्रामाण्यम् इति प्राप्ते। न, अत्र प्रमाणं किमपि नास्ति इति न, प्रमाणं वर्तते, व्याकरणमेव प्रमाणं। व्याकरणानुसारेण अशु व्याप्तौ इत्यस्मात् धातोः औणादिके वप्रत्यये सति
तालव्यत्व निर्णयात् अत्र तालव्य शकारः एव भवितव्यः इति निर्णयः क्रियते शास्त्रेण, न तु अत्र किमपि नियामकं नास्ति इति न अभिप्रेतव्यं वर्तते इति सिद्धान्ती कथयति। तालव्यत्व निर्णयात् तस्मात् अश्वालम्बन शास्त्रमिदं प्रमाणम् इति सिद्धान्तः उच्यते। अत्र श्लोके विषयः सङ्गृहीतः वर्तते। अश्वालम्बन शास्त्रस्य अश्वमालभेद इति शास्त्रस्य दन्त्यतालव्य संशयात् अमात्वे प्राप्ते अप्रामाण्ये प्राप्ते पूर्वपक्षः अदन्त्य निर्णीतिः निर्णयः इत्यर्थः। निर्णीतिः इत्युक्ते निर्णयः। किमिति निर्णयः? अदन्त्य निर्णीतिः इत्युक्ते तालव्य शकारः एव वक्तव्यः, न तु दन्त्य सकारः इति निर्णीतिः आप्तो निर्णीतिः आप्तोक्त व्याकृतेः बलात्, आप्तोक्तेन व्याकरणेन व्याकरणबलात् निर्णीयते इति कृत्वा आप्तः इत्युक्ते अत्र ऋषिः एव, पाणिन्यादि ऋषयः, तैः उक्तत्वादेव अत्र निर्णयः भवितुमर्हति इति कृत्वा अस्य वाक्यस्य प्रामाण्यं वर्तते एव इति एतावता व्याकरणाधिकरणम् अत्र समाप्यते। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।